श्रीदुर्गासप्तश्लोके ॐ अस्य श्रीदुर्गासप्तश्लोकी स्तोत्रमन्त्रस्य नारायणऋषिः अनुष्टुप्छन्दः श्रीमहाकालीमहालक्ष्मीमहासरस्वत्यो देवता श्रीदुर्गाप्रीत्यर्थं सप्तश्लोकी दुर्गापाठे विनियोगः ज्ञानिनामपि देवी सीदेवी भगवतीः सा बालादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीति मशेषजन्तो स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्रदुःखभयहारिणि कात्वदन्या सर्वोपकारकरणाय सदार्दचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते शरणागत दीनार्द परित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्याहि नो देवि दुर्गे देवि नमोऽस्तु ते तुष्टा रुष्टा तु कामान् सकला नभीष्टा त्वामाश्रितानां न विपन्नरानां त्वामाश्रिता श्रयतां प्रयन्ति सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्य మస్మద్వైరి వినాశనం శ్రీ దుర్గా సప్త్లోకి సంపూర్ణం నమస్కారం ధన్యవాదాలు